इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। लोकसभा निर्वाचनस्य द्वितीयचरणाय नामाङ्कनस्य अद्य अन्तिमतिथिः वर्तते। भारतीय जनता पार्टी दलस्य वरिष्ठनेता प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् एनडीए सर्वकारः भारतं विकसितदेशं कर्तुं सर्वान् प्रयत्नान् करोति। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या अद्य मुम्बय्याः भारतीय प्रौद्योगिकी संस्थाने भारतस्य प्रथम स्वदेशी CAR-T चिकित्सा इति राष्ट्राय समर्पितवती। परीक्षणं सामरिकबलं SFC रक्षा अनुसंधान विकास संगठनं DRDO इत्यनयोः परस्परसहयोगेन ओडिशातः अग्नि प्राइम इति प्रक्षेपणास्त्रं सफलतया प्रक्षेपितम्। अपि च IPL इति क्रिकेट क्रीडायाम् अद्य सायम् अहमदाबादे गुजरात टाइटन्स दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। लोकसभा निर्वाचनस्य द्वितीयचरणाय नामाङ्कनस्य अद्य अन्तिमतिथिः वर्तते। अस्मिन् चरणे मणिपुर लोकसभा क्षेत्रेण सह 12 राज्याणां केन्द्रशासितप्रदेशानां च 88 निर्वाचनासनेषु निर्वाचनं भविष्यति। मणिपुर निर्वाचनक्षेत्रस्य एकस्मिन् भागे प्रथमचरणे मतदानं भविष्यति। केरलस्य 20, कर्णाटकस्य 14, राजस्थानस्य 13, उत्तरप्रदेश महाराष्ट्रयोः च क्रमशः 8, मध्यप्रदेशस्य 7, असम बिहारयोः क्रमशः 5, पश्चिम बंगाल छत्तीसगढ़योः च क्रमशः 3 निर्वाचनासनेषु अस्मिन् चरणे मतदानं भविष्यति। एतदतिरिच्य त्रिपुरा जम्मूकश्मीरयोः अपि अस्मिन् चरणे मतदानं भविष्यति। द्वितीयचरणस्य मतदानम् अप्रैल मासस्य 26 दिनाङ्के भविष्यति। जम्मूकश्मीरं विहाय सर्वेषु राज्येषु केन्द्रशासितप्रदेशेषु च नामाङ्कनसमीक्षा अप्रैल मासस्य 5 दिनाङ्के भविष्यति। जम्मूकश्मीरे अप्रैल मासस्य 6 दिनाङ्के नामाङ्कनसमीक्षा भविष्यति। भारतीय जनता पार्टी दलस्य वरिष्ठनेता प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् एनडीए सर्वकारः भारतं विकसितदेशं कर्तुं सर्वान् प्रयत्नान् करोति। बिहारस्य जमुईनगरे निर्वाचनसभां सम्बोधयन् सः अवदत् यत् भारतं प्रथमदेशः अस्ति यत् चन्द्रमसः दक्षिणध्रुवे ससाफल्यम् अन्तरिक्षयानम् अवातारयत्। निर्वाचनसभां सम्बोधयन् सः अवदत् यत् भारतम् अधुना विश्वस्य 5 बृहत्तमा अर्थव्यवस्था अस्ति। श्रीमोदिना प्रोक्तं यत् आतङ्किगतिविधिषु संलग्नानां समर्थकाः भारतेन यथोचितं प्रत्युत्तरिताः। सः अवदत् यत् ये बिहारस्य युवकानां कृते किमपि हितकरं कार्यं कर्तुं न शक्नुवन् ते युवकेभ्यः भूमिम् अधिगृह्य तान् रेलसेवासु नियोजितवन्तः। प्रधानमन्त्री उक्तवान् यत् पूर्वसर्वकाराणां कार्यकाले पुरातनानि जर्जरावस्था प्राप्तानि च रेलयानानि प्रचालितानि आसन्, परन्तु अधुना सम्पूर्णदेशेन सदृशं बिहारस्य जनाः अपि वन्दे भारत रेलयानेन यात्रां कुर्वन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या अद्य मुम्बय्याः भारतीय प्रौद्योगिकी संस्थाने भारतस्य प्रथम स्वदेशी CAR-T चिकित्सा इति राष्ट्राय समर्पितवती। अवसरेऽस्मिन् तया प्रोक्तं यत् CAR-T सेल् चिकित्सा अतीव सुलभा वर्तते। इयं चिकित्सा जनेभ्यः कृते नूतनाशाः प्रदास्यति। तया कथितं यत् इयं चिकित्सा अनेकरोगेभ्यः जीवनप्रदाने सफला भविष्यति। महाराष्ट्रस्य राज्यपालः रमेश बैसः प्रोक्तवान् यत् CAR-T सेल् चिकित्सा न केवलं वृद्धरोगिभ्यः अपि तु बालकानां कृते अपि लाभप्रदा भविष्यति। अत्रावसरे प्रौद्योगिकी संस्थान मुम्बय्याः निदेशकः प्रोफेसर सुभाषिष चौधरी, टाटा मेमोरियल सेंटर इत्यस्य निदेशकः प्रोफेसर सुदीप गुप्ता च सहैव अन्येपि गणमान्याः तत्र उपस्थिताः आसन्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। यः ओडिशातः अग्नि प्राइम इति प्रक्षेपास्त्रं सफलतया प्रक्षेपितम्।
एतत् प्रक्षेपणम् ओडिशा नगरस्य डॉक्टर एपीजे अब्दुल कलाम द्वीपात् परीक्षणं सामरिकबलं SFC रक्षा अनुसंधान विकास संगठनं DRDO इत्यनयोः परस्परसहयोगेन सञ्जातमासीत्। रक्षा मन्त्रालयस्य अनुसारं नवीनश्रेण्याः बैलिस्टिक प्रक्षेपणास्त्रम् अग्नि प्राइम इत्यनेन सर्वाणि परीक्षणलक्ष्याणि प्रपूरितानि, येन तस्य कार्यक्षमतायाः विश्वसनीयता संसिद्धा जाता। रक्षामन्त्री राजनाथ सिंहः अग्नि प्राइम प्रक्षेपणास्त्रस्य सफलपरीक्षणम् अधिकृत्य DRDO SFC सशस्त्रसेना इत्येतेषाम् अभिनन्दनं कृतवान्। सः अवदत् यत् प्रक्षेपणास्त्रस्य सफलविकासः तस्य सेनायां प्रवेशः च सशस्त्रबलानां कृते महत्वपूर्णः सिद्धः भविष्यति। कांग्रेस दलस्य वरिष्ठनेत्री सोनिया गांधी, केन्द्रीय मन्त्री अश्विनी वैष्णवः च अद्य राज्यसभायाः सांसदरूपेण शपथवचनं स्वीकृतवन्तौ। राज्यसभायाः सभापति जगदीप धनखड़ वर्यः ताभ्यां शपथवचनं ग्राहितवान्। 12 अन्ये नवनिर्वाचिताः राज्यसभा सांसदाः अपि शपथवचनं स्वीकृतवन्तः। एतेषु भारतीय जनता पार्टीति दलस्य RPN सिंहः, जनता दलस्य संजय कुमार झा, कांग्रेस दलस्य अजय माकनः च सम्मिलिताः सन्ति। केन्द्रीयान्वेषण विभागेन शौकत अलीः सऊदी अरबतः भारतम् आनेतुं प्रयतते। शौकत अलीः राष्ट्रियान्वेषण विभागस्य वाञ्छित अपराधिनां सूच्याम् अस्ति। सऊदी अरबतः जयपुरं प्रति 18 किलोग्राम मितस्य अनधिकृत सुवर्ण आयातस्य प्रकरणे NIA विभागेन प्रख्यापिते आरोपपत्रे 18 जनानां सूच्यां शौकत अली इत्यस्य नाम अपि अस्ति। केन्द्रीयान्वेषण विभागेन सऊदी अरबस्य राष्ट्रीय केन्द्रीय विभाग इत्यनेन सह इंटरपोल इत्यस्य माध्यमेन शौकत अलीं भारतं प्रत्यानेतुं समन्वयं कृतमस्ति। ताइवान देशे भूकम्पेन मृतकानां संख्या समेध्य 9 परिमिता समभवत्। यः पूर्वी तटे भूकम्पः 7.4 मितेन वेगेन समङ्कितः। भूकम्पेन ताइपेई इत्यस्य हुलियेन क्षेत्रं सहैव पर्वतीय क्षेत्राणि च गंभीरतया प्रभावितानि। अधिकारिभिः 9 मृतकानां पुष्टिः कृता। सहैव कथितं यत् सहस्राधिकाः जनाः व्रणिताः सन्ति। अस्मात् कारणात् केषुचित् स्थलेषु भूस्खलनमपि अभवत्। जिन्वेन किंगशुई भ्वान्तरित मार्गेषु अपि बहवः जनाः बद्धाः सन्ति, अतः एतदर्थं सुरक्षाभियानं प्रवर्तते। अनेन भूकम्पेन हुलियेन क्षेत्रे महती क्षतिः सञ्जाता। भूकम्पप्रभावेण बहूनि भवनानि भग्नानि सन्ति, मार्गाणि अपि अवरुद्धानि जातानि। सहैव रेलमार्गाणि अपि बाधितानि सन्ति। ताइवानस्य निवर्तमान राष्ट्रपतिना त्साई इंग-वेन इत्यमुना द्वीपे 7.4 मितस्य भीषणस्य भूकम्पस्य अनन्तरं समर्थनप्रदानाय प्रधानमन्त्रिणे नरेन्द्र मोदिने धन्यवादः ज्ञापितः। इतः पूर्वम् एकेन सार्वजनिकसन्देशमाध्यमेन श्रीमोदिना भूकम्पेन दुरापन्नं हानिम् उद्दिश्य दुःखं प्रकटितमासीत्। IPL इति क्रिकेट क्रीडायाम् अद्य अहमदाबादस्य नरेन्द्र मोदी स्टेडियम इति क्रीडाङ्गणे सायं 7:30 गुजरात टाइटेंस दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। यह जाते क्रीडाद्वन्द्वे कोलकाता नाइट राइडर्स दलेन दिल्ली कैपिटल्स दलं 6.1 धावनाङ्के पराजितम् आसीत्। मुख्यवार्ताः पुनरेकदा। लोकसभा निर्वाचनस्य द्वितीयचरणाय नामाङ्कनस्य अद्य अन्तिमतिथिः वर्तते। भारतीय जनता पार्टीति दलस्य वरिष्ठनेता प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् NDA सर्वकारः भारतं विकसितदेशं कर्तुं सर्वान् प्रयत्नान् करोति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य मुम्बय्याः भारतीय प्रौद्योगिकी संस्थाने भारतस्य प्रथम स्वदेशी CAR-T चिकित्सा इति राष्ट्राय समर्पितवती। परीक्षणं सामरिकबलं SFC रक्षा अनुसंधान विकास संगठनं DRDO इत्यनयोः परस्परसहयोगेन ओडिशातः अग्नि प्राइम इति प्रक्षेपणास्त्रं सफलतया प्रक्षेपितम् इति वार्ताः।